अस्तु मान्यः। मङ्गलाचरणं कुर्मः। ॐ युष्मान् देव सवितर्दुरितानि तरासु वा यद्भद्रं तन्न आसु वा। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मनुत्रयम्। श्रौत्रार्हन्ति च नैर्गुण्यैर्महर्षिभिरहरदिगुन्तोष्टुयमानोऽप्यगुणो विभृतिजयतेतरान् पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः पाणिनिकाध्यायनपतञ्जलिभ्यः शब्दविद्यासम्प्रदायकर्तृभ्यो निमर्षिभ्यो मुनिभ्यो गुरुभ्यश्च नमो नमः। नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः मान्यः। अस्माभिः गते पाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र पूर्वकृदन्तप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य चतुष्षष्टितमः पाठः गतपाठः अस्माकं क्रमे प्रवृत्तः अभूत्। अस्मिन् पाठे सर्वादौ तावत् वयं सूत्रं पठितवन्तः। तत्र इस्मन्त्रं क्विषु च इति। अत्र इस् मन् त्रन् च क्वि एते प्रत्ययाः यदा परतः भवन्ति तदा यः कोऽपि छकारादिः धातुः तस्य उपधायाः ह्रस्वः भवति इति। नैव छकारादिः यः छादधातुः णिजन्तः तस्य उपधायाः ह्रस्वः भवति इति अस्य सूत्रस्य अर्थः दृष्टः। येषु छादेर्ह्रस्वः स्यात्। ततः प्रकृते तद् तनुं छादयति इति विग्रहे तनु उपपदे छादधातोः णिजन्तस्य ह्रस्वः कृतः। क्विप् प्रत्ययः तु अत्र क्विप् च इत्यनेन अस्माभिः दृष्टः। अनुच्छत् तदनन्तरं प्रतान् प्रशान् प्र उपसर्गपूर्वकः यः तन् धातुः तस्य तत्र तस्मात् क्विप् प्रत्ययं विधाय अनुनासिकस्य पिच्छलोः ङीति इत्यनेन सूत्रेण उपधायाः दीर्घं कृत्वा प्रतान् इति रूपं साधितं। किञ्च प्र उपसर्गपूर्वकात् शमधातोः क्विप् प्रत्ययान्तः प्रशान् इति शब्दः साधितः। तत्र धातुः तु शम्, परन्तु मोनो धातोः अनेन सूत्रेण मकारस्य नकारादेशः अपि तत्र कृतः। ततः छोः शूडनुनासिके च इत्यनेन क्विप् प्रत्यये परतः तत्र दिव धातुः यः तस्य वकारस्य ऊठ इति आदेशः कृतः। ततः अक्षद्यूः इति रूपं साधितम्। तदनन्तरं तत्र ज्वरत्वरस्त्रीव्यविमवामुपधायाश्च इति सूत्रेण तत्र ऊठ आगमम् उपधावकारयोः ऊठ आदेशं च कृत्वा तत्र जृवयोः नैव ज्वररोगे इति धातोः क्विप् प्रत्ययं कृत्वा जूः जूरौ जूरः इत्यादीनि रूपाणि साधितानि। किञ्च नित्वरा सम्भ्रमे त्वरधातोः तूः तुरौ तूरः तूरौ तूरः इत्यादीनि रूपाणि साधितानि। किञ्च स्रिवुगतिशोषणयोः इति स्रिवधातोः ऊठ इति सम्प्रसारणं कृत्वा स्रूः स्रूरौ स्रूरः इत्यादीनि रूपाणि साधितानि। किञ्च तत्र
जनान् अवति इति अर्थे जन इति उपपदे अवरक्षणे इति धातोः क्विपि ऊठ् आदेशं ज्वरत्वर इत्यादिनां कृत्वा जनौः जनावौ जनावः इत्यादि निरूपाणि साधितानि। किंच मव बंधने इति धातोः क्विप् प्रत्ययं कृत्वा ज्वरत्वर इत्यादि सूत्रद्वारा ऊठ् इति आदेशं कृत्वा मुहुः मुवौ मुवः इत्यादि निरूपाणि साधितानि। सु इति उपपदे सुमुः सुम्वौ सुम्वः इत्यादि निरूपाणि साधितानि। किंच मूर्च्छा कौटिल्ये मूर्च्छा मोहन समुच्छ्राययोः इति धातोः क्विप् प्रत्ययं कृत्वा तत्र मुहुः मुरौ मुरः इमानि रूपाणि साधितानि। अत्र राल्लोपः इत्यनेन सूत्रेण तत्र नाम छकारस्य लोपे सति एतद्रूपं रोरूप उपधाय दीर्घ इक इत्यनेन दीर्घादिकं कृत्वा मूः मूरौ मूरः इत्यादि रूपाणि साधितानि। किञ्च ध्रुवी हिंसायाम् इति धातोः क्विप् प्रत्ययं कृत्वा ताल्लोपः इत्यनेन सूत्रेण वकारस्य लोपं कृत्वा तत्र धूः धुरौ धुरः इत्यादीनि च रूपाणि अस्माभिः साधितानि क्रमशः। क्विप् प्रत्ययस्य प्रसङ्गः तु अस्ति एव, परन्तु क्विप् प्रत्ययसम्बद्धाः अन्यविधाः ये विशेषाः तेऽपि अत्र अस्माभिः दृष्टाः मन्यः। एषः चतुष्षष्टितमः पाठः अस्य पूर्वकृदन्तप्रकरणस्य अस्माकं क्रमे प्रवृत्तः अभूत्। इदानीं तावत् पञ्चषष्टितमः पाठः पूर्वकृदन्तप्रकरणस्य अस्य आरब्धः भवति। तत्र वयं मन्ये गते पाठे पठितः विषयः भवतां स्पष्टः स्यात्। अग्रिमं सूत्रम् इदानीं पठामः। अग्रे सूत्रमस्ति अधुना गमः क्वौ इति। गमः इति षष्ठीविभक्तेः एकवचनान्तं पदं भवति। क्वौ इति तु सप्तम्यन्तं पदं भवति, सप्तमी विभक्तेः एकवचनान्तं पदं भवति। तत्र एतत् सूत्रं तृतीयाध्यायस्थं नास्ति। अत्र लेखने दोषः अस्ति, एकवारं भवन्तः अपि परिशीलयन्तु। षष्ठाध्यायस्य एतत् सूत्रम् इति चिन्तयामि। आमाचार्य आम्, तदेव षष्ठे अध्याये चतुर्थपादे चतुर्थपादे 40 सूत्रम् एतत्। अत्र लेखने दोषः अस्ति। अत्र अनुदात्तोपदेशवनतितनोत्यादिनाम् अनुनासिकलोपो झलिङ् इति सूत्रात् अनुनासिकलोपः इति अनुवर्तते। अङ्गाधिकारे इदं सूत्रं भवति। सूत्रस्य अर्थः पश्यन्तु। अनुनासिकलोपः स्यात् शेषपूरणेन सूत्रार्थः उक्तः अस्ति, नाम गमः क्वौ इत्यपि योजयित्वा वाक्यं करणीयम्। अनुनासिकलोपः स्यात् गमः क्वौ, अथवा गमः अनुनासिकलोपः क्वौ स्यात्, अथवा गमः अनुनासिकलोपः स्यात् क्वौ, एवं रीत्या सूत्रार्थः अवगन्तव्यः। गम् गम्लु धातुः वर्तते, गमनार्थकः प्रसिद्धः वयं जानीमः। तस्मात् तस्य धातोः यः अनुनासिकवर्णः अस्ति सः च तस्मिन् विद्यमानः मकारः, तस्य लोपः भवति। कदा? क्वि यदा परतः भवति तदा। तर्हि तत्र उदाहरणं प्रस्तुतं वर्तते। अङ्गगत अङ्गगत् इति। तर्हि प्रकृते अङ्गं गच्छति इति विग्रहः क्रियते। महोदय अङ्गङ्गत् किमर्थम्? कः प्रश्नः महोदय? अङ्ग अङ्गगत् अङ्गगत्। अङ्ग इति देशविशेषस्य नाम अस्ति महोदय।
विशिष्य। यथा बङ्गप्रान्तम् अस्ति खलु, बङ्ग, तद्वद् हम्म, अङ्गदेशोऽपि वर्तते एकः, महाभारतादिषु सङ्कीर्त्यते। तद्विषये इतिहासः द्रष्टव्यः। अतः अङ्ग इति नाम शरीरस्य अङ्गम्, अवयवः हम्म, इति न, अङ्गाख्यः कश्चन देशविशेषः। पश्यामः, व्याख्याता अपि किमपि उक्तवान्। अस्तु। दुर्वी अनुनासिकविशेषपूर्णं। अत्र पश्यन्तु। अङ्गदेशं गच्छति इति विग्रहः। अत्र पश्यन्तु, व्याख्यायां पश्यन्ति, अङ्गाख्यं देशं गच्छति इति विग्रहः न? अङ्ग इत्याख्यम्, इत्याख्यः कश्चन देशः वर्तते। तं देशं प्रति गच्छति यः सः अङ्गगत् इति भवति। एषः अभिप्रायतः एवं विग्रहः प्रदर्शितः। अङ्गं गच्छति इति साक्षात् विग्रहः वक्तुं शक्यते। तस्य अभिप्रायः एषः, नाम अङ्गम् इति आख्या नाम नाम अस्ति यस्य देशस्य, तं देशं गच्छति इति। अस्तु। हा, तर्हि प्रकृते अङ्ग इति उपपदे गम् धातोः क्विप् प्रत्ययः भवति। क्विप् च इत्यनेन सूत्रेण तस्य सर्वलोपः। अङ्ग गम्, ततः गमः क्वौ इत्यनेन सूत्रेण क्विप् प्रत्ययः तु परतः भवत्येव, प्रत्ययलक्षणेन वा कथञ्चित् वा तस्य उपस्थितिः भवत्येव। अतः गमः क्वौ इत्यनेन सूत्रेण गम् धातुः मकारस्य तत्र लोपः भवति, अङ्ग ग इति जायते। ततः ह्रस्वस्य पिति कृति तुक् इत्यनेन सूत्रेण तुगागमः भवति। अङ्ग ग त्, अङ्ग गत् इति रूपं तत्र सिद्धं भवति, अङ्गगत्। समीचीनं, स्पष्टम्। आं महोदय, स्पष्टम्। इदानीं तत्र अङ्गत् प्रातिपदिक एव महोदय। अङ्ग अनुनासिकलोपः इत्युक्ते मकार मकारस्य लोपः भवति। मकारस्य तदनन्तरं लोपः। तुगागमः भवति, ह्रस्वस्य पिति कृति तुक् इत्यनेन तुगागमः भवति, तस्य त अवशिष्यते, अङ्गगत् इति जायते। अतः अङ्गत्। अतः कृदन्तं प्रातिपदिकम् एतत् सिद्धं भवति, अङ्गगत् इति। अङ्गगत्, आम्। तकारान्त पुल्लिङ्गशब्दानां रूपाणि यथा तद्वत् तस्यापि रूपाणि भविष्यन्ति। अङ्गगत्, अङ्गगतौ, अङ्गगतः। शत्रुन्तरूपम्। अङ्गदेशं यः गच्छति सः अङ्गगत् इति, तथा। इदानीं तत्र वार्तिककारः किं वदति नाम, केवलं गमधातोः यः मकारः अन्त्यः, तस्य स्थाने एव अनुनासिकः अपेक्षितः इति नास्ति। केचन अन्येपि धातवः सन्ति, क्षन्तव्य, अनुनासिक इति न, अनुनासिकलोपः केवलं गमधातोः एव अपेक्षितः इति नास्ति। केचन अन्येपि धातवः सन्ति येषां धातूनां तत्र अनुनासिकलोपः अपेक्षितः अस्ति। तर्हि तदर्थं वार्तिकम् उच्यते, गमादीनामिति वक्तव्यम् इति। नाम लक्ष्यानुरोधेन तत्र गमादिः इति कश्चन एकः गणः एव करणीयः। अतः एकं गणं विधाय गमादिषु ये सन्ति केचन अनुनासिकान्ताः धातवः, तेषाम् अनुनासिकान्तानां धातूनाम् अनुनासिकस्य लोपः करणीयः इति
सूत्रे कथनीयं केवलं गम् धातोः एव अनुनासिकलोपः इति न इति कथयति। तेन किं भवति? तेन पुरी तत् संयत् सुनत् इत्यादीनि अपि रूपाणि सिद्ध्यन्ति। तत्र पुरी तत् पुरी तत् इति रूपं भवति। तत्र पुरीं तनोति। पुरी इति इकारान्तः कश्चन शब्दः। पुरीं तनोति इति विग्रहे पुरी उपपदे कर्मण्युपपदे तन धातुः क्विप् प्रत्ययः भवति क्विप् चैत्यनेन। ततः तत्र तन धातोः यः नकारः तस्य नाम सः अनुनासिकः खलु, तस्य नकारस्य लोपः भवति गमादीनामिति वक्तव्यमिति वार्तिकेन। यतः एषः तु गम् धातुः भिन्नः धातुः अस्ति, तत् सूत्रेण न सम्भवति। अतः गमादीनाम् इति वक्तुमिति धातुः नकारस्य लोपः जातः। पुरी पुरी त इति स्थितिः जाता। पुरी त इति स्थितिः यदा जायते तदनन्तरं तदेव ह्रस्वस्य पिति कृति तु कृतेन तु गागमः भवति। पुरी तत् इति जायते, सुप्रत्ययः भवति, तस्य तु हल्न्यादिन लोपः भवति। अत्र पुरी इति पूर्वपदं यः अस्ति तस्य ह्रस्व इकारस्य एषः दीर्घः ईकारः क्रियते। तदर्थम् अत्र सूत्रं पश्यन्तु व्याख्यात्र किञ्चित् सूत्रं स्मारितमस्ति। न हि वृति वृषि व्याधि रुचि सहित अनिषुक्वौ षष्ठाध्यायस्य एव एतत् सूत्रं भवति तृतीयपादस्य। अनेन पश्यन्तु पूर्वपदस्य दीर्घः अर्थात् पुरी इत्यत्र यः ह्रस्वः इकारः तस्य दीर्घः क्रियते। पुरी तत् इति रूपं सिद्धं भवति। वदति पश्यन्तु अत्र पुरिः हृदयाख्यः मांसखण्डविशेषः। नाम हृदये प्राणिनां हृदयं यद्भवति तस्य एकः मांसखण्डविशेषः भवति पुरिः। पुल्लिङ्गे अस्ति एषः शब्दः, हरिशब्दवत् रूपाणि भवन्ति। तं तनोति। पश्यन्तु तं तम् अर्थात् पुरीं तनोति आच्छादयति। हृदयकमलाच्छादको मेदो विशेषः। अस्माकं हृत्कमलं यद्भवति, हृत्कमलं नाम तद् हृदयस्य अन्तः विद्यमानः मांसखण्डविशेषः तस्य आच्छादनं करोति, बहिर्भागात् आच्छाद्य तिष्ठति। शब्दान्तरे हि वक्तव्यं चेत् हृदयस्य अन्तः यः सुकोमलभागः अस्ति तस्य बहिर्भागेण यत् मांसावरणं भवति हृदये मेदो विशेषः। मेदः नाम तद् मांसविशेषः। सः मांसविशेषः पुरी तत् भवति इति। पुरी तता हि हृदयमाच्छाद्यते इति श्रुतिः इति कर्किभाष्ये कुत्रचित् उक्तमस्ति। तदेव तनेः क्विपि नकारलोपे तुक् न हि वृत्तिविषि इत्यनेन दीर्घे पुरी तत् इति रूपं सिद्धं भवति इति भावः। सम्यक् स्पष्टम्? स्पष्टं महोदय। हा। एवमेव महोदय, पुरीः हृदयक्यः हृदयाख्यः इत्युक्ते अदे द्वौ मिलितं कथं? नाम पुष्पस्य पुरी तत् पुनस्य अभिप्रायः नाम किं ज्ञातुम् इच्छति भवती? पुरीः हृदयाख्यः
मांस मांसखण्डविशेषः। पुरिः पुरिः मीन्स् हृदये, हृदयाख्या नाम हृदयम् इति, हृदयस्य मांसं यद् भवति, मांसखण्डः यः भवति हाँ हाँ सः भवति पुरिः। तं तनोति नाम आच्छादयति, आच्छाद्य स्थापयति, अस्तु सः पुरितत् भवति। यथा इदानीं सामान्यतया किमपि एवं हृदयस्य एवम् आकृतिं वदन्ति खलु, किमपि तथा रीत्या सिम्बल् अपि दृश्यते, एकं कल्पनां कुर्मः। तत्र अन्तः मांसखण्डः यः वर्तते हम्म सः पुरिः। बहिर्भागात् हृदयम् आच्छाद्य तिष्ठति यः मांसखण्डः सः पुरीतत् इति भावः। अस्तु इदानीम् अवगतम्। आ, तर्हि अग्रे अत्र रूपमस्ति संयत् इति। संयत् इत्यत्र विग्रहः भवति अस्य पदस्य, संयच्छति इति संयत्, यः संयमनं करोति। सम उपसर्गपूर्वकः यम उपरमे इति धातुः भवति। सं यम इति स्थितौ क्विप् च इत्यनेन क्विप् प्रत्ययः क्रियते, संयम क्विप्, तस्य सर्वलोपः। गमादीनामिति वक्तव्येन सूत्रेण मकारस्य लोपः भवति। किम् अवशिष्यते? संज्ञा इति अवशिष्यते। ततः ह्रस्वस्य पिति तु कित्यनेन तु आगमः भवति संयत, संयत्। ततः विभक्तिकार्ये कृते संयत्, संयतौ, संयतः इत्यादीनि रूपाणि अत्र भवन्ति। नाम सम्यक् उपरमणं करोति यः सः संयत् इति भवति। अत्र व्याख्यात्र यमेः क्विप् मलोपे तुक् इति एतावदेव उक्तमस्ति। सम्यक् तत्र तदेव सु इति उपसर्गम् अपि च धातोः अर्थं विधाय अस्य शब्दस्य अर्थस्य अनुमानं कर्तुं शक्नुमः। सम्यक्। एवम् एकं रूपमस्ति सुनत्। अत्र सु उपसर्गपूर्वकात् नम् धातुः, णम प्रह्वत्वे इति भवति खलु, नम् धातोः क्विक् चैत्यनेन क्विप् भवति, तस्य सर्वलोपः। सं नम् क्विप्। ततः गमादिनामिति वक्तुमित्यनेन वार्तिकेन मकारस्य लोपः भवति। सं न इति जायते, ह्रस्वस्य पिति कृते इत्यनेन तु आगमः भवति। सन् न त, क्षन्तव्यः, सन् नास्ति खलु, सु अस्ति। हा, सु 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 उपसर्ग, सुनत्। सुनमति इति विग्रहः वस्तुतः। सुनमति, नमति, नमतः, नमन्ति रूपाणि। अतः सुनमति नाम सम्यक्तया नमनं, नमस्कारं करोति यः सः सुनत् भवति। अतः अत्रापि नम धातोः वार्तिकेन नासिकलोपः, तुगागमः, क्विप् तु भवत्येव, तस्य तु सर्वलोपः भवत्येव, सुनत् इति रूपं सिद्धं भवति। सम्यक् स्पष्टम्? स्पष्टं महोदय। सु उपसर्गः अस्ति खलु? आमा उपसर्ग, आमां। सु उपसर्ग। अत्र पुनः एकं वार्तिकम् उच्यते, विशेषतया प्रयोगद्वयस्य साधनाय। वार्तिकमस्ति अग्रे, ऊचगमादीनामिति वक्तव्यं लोपश्च, ऊचगमादीनामिति वक्तव्यं लोपश्च इति अस्ति। अस्य कः अर्थः? अर्थात् येषां गमादीनाम् अधुना चर्चा कृता, तेषां ते एते ये गमादयः सन्ति,
तेषाम् ऊकारान्तादेशः वक्तव्यः। तत्रापि गम् इति धातोः एकक्षणम्। आम्, तर्हि तत्र गमादिगणे ये धातवः पठिताः सन्ति तेषां धातूनां यः उपधा वर्णः तेषां तु ऊकारान्तादेशः भवति इत्येकः विषयः। किञ्च गमादिनाम् ऊ इति आदेशः वक्तव्यः इत्येकं कार्यमेतेन वार्तकेन उच्यते। अग्रिमं कार्यमुच्यते लोपश्च। लोपोऽपि भवति, नाम यथा गमादिनाम् इति वक्तव्यमिति प्राक्तनेन वार्तिकेन अनुनासिकस्य लोपः कृतः, तद्वत् एतद् वार्तिकमपि अनुनासिकस्य लोपं करिष्यति। परन्तु उ इति आदेशं तत्र गमादिषु पठिताः ये धातवः तेषां धातूनाम् उपधाभूतः वर्णः यः अस्ति तस्य स्थाने ऊकारादेशमपि करिष्यति इति। तत् पश्यन्तु, अत्र व्याख्यात्रापि कथयति। गमा व्याख्यात्रापि उक्तं गमादीनाम् उपधायाः ऊभावश्च इति वक्तव्यम् इत्यर्थः। लोपश्च नाम वार्तिके लोपश्च इत्यपि उक्तं खलु। चकारात् अनुनासिकलोपः समुच्चीयते इति भावः इति च उक्तम् इति वार्तिकस्य अर्थः। यदा इदानीम् उदाहरणसमन्वयनं करिष्यामः तदा इतोपि वार्तिकार्थः स्पष्टतरः भवतां भविष्यति। उदाहरणद्वयमस्ति, अग्रे गूः अग्रे भ्रूः इति। तर्हि पश्यन्तु, अत्र पश्यन्तु, विग्रहं पश्यन्तु। अग्रे गच्छति इति विग्रहः। तर्हि अग्रे गच्छति इति विग्रहे अग्रे इति एदन्तः निपातः भवति। नैव, अग्रे इति सप्तम्यन्तमेव, परन्तु अलुक् समासः अत्र भवति। तत् पश्यन्तु, अग्रे गच्छति इति विग्रहः खलु। तर्हि अलौकिकविग्रहः कथम्? अग्र अग्र ङि गम् क्विप्। क्विप् प्रत्ययः प्रकृते क्विप् च इत्यनेनैव करणीयः। ततः कृदन्तत्वात् किं तत् कृत्तद्धितसमासाश्चेत्येन प्रातिपदिकसंज्ञा प्रातिपदिकसंज्ञायाः परं तत्र आम् गम् नाम एतेन वार्तिकेन यद् वार्तिकम् अस्माभिः आरब्धम् ऊचगमादीनामिति वक्तव्यं लोपश्च अनेन तत्र गम् धातोः यः अकारः अस्ति तस्य तु ऊकारादेशः। का स्थितिः जाता? अग्र ङि गूम् क्विप्। क्विपः तु सर्वलोपः भवति, किञ्च गूम् इत्यत्र मकारः अधुना यः अस्ति तस्यापि लोपः भवति। अग्रे गू इति जातम्। अग्रङि गू इति जातम्। इदानीं सुपो धातु प्रातिपदिकयोः इत्यनेन ङि विभक्तेः लोपः प्राप्यते, परन्तु लुक् प्राप्यते, परन्तु सः न भवति। कुतः न भवति? तत्पुरुषे कृतिबहुलम्। एषः नाम तत्पुरुषसमासप्रसङ्गः अपि अस्ति एव खलु। यतः उपपदप्रसङ्गः यत्र वर्तते तत्र उपपदसमासः भवति। उपपदसमासश्च तत्पुरुषस्य भेदविशेषः इति वयं जानीयाम। अतः तत्पुरुषसमासे कृदन्तप्रत्यये परतः तत्र अलुक् भवति, नाम ङि विभक्तिः यत्र न लुप्यते, कण्ठे कालः इत्यादिषु यथा तथा। अतः प्रकृते गुणे सति नाम ङि प्रत्ययः तथैव तिष्ठति, तस्य इकारः अवशिष्यते। अग्र इ गू गुणः कृतः अग्रे गू, विभक्तिकार्यं कृतं चेत् अग्रे गूः इति रूपं भवति। ततः यथा अ, षड् लिङ् प्रकरणे तत्र वयं स्वयंभू इति शब्दं पठामः खलु, ऊकारान्तपुल्लिङ्गं। तद्वत् अस्य रूपाणि भवन्ति, अग्रे गूः इति एकं रूपम्। नाम अग्रे यः गच्छति सः। अग्रे भ्रूः इति अत्र रूपान्तरम् अस्ति।
तर्हि अग्रे भ्रूः नाम अग्रे भ्रमति, तत्र भ्रमो धातुः भवति खलु, भ्रमो कम्पने, भ्रमो किञ्चित् चलने, भ्रमो चलने, विचलने, एतादृशेषु अर्थेषु भ्रमधातुः भवति। तर्हि अग्रे भ्रमति, यः अग्रे अग्रे भ्रमणं करोति, पृष्ठे न भवति, अग्रे गत्वा भ्रमणं करोति, स अग्रे भ्रूः इति भवति। तर्हि अत्रापि कथम्? अग्रे इति उपपदे सप्तम्यन्तम् उपपदं यथा गते उदाहरणे ज्ञातं तद्वद् अत्रापि ज्ञातव्यम्। तर्हि अग्रे अग्रे इति उपपदे भ्रम धातोः प्रकृते अपि कुत् प्रत्ययः कुच् इत्यनेन तस्य सर्वलोपः कार्यद्वयं भविष्यति। भ्रम धातोः यः रेफोत्तरवर्ती अकारः तस्य ऊ भावः, नाम ऊ इति आदेशः। अग्रे भ्रूम् एतेनैव वार्तिकेन मकारस्य लोपः अपि अग्रे भ्रू इति ऊकारान्तं प्रातिपदिकं सिद्धं भवति, ततः अग्रे भ्रूः इति रूपं सिद्धं भवति मान्याः। एवम् अस्य वार्तिकस्य एते विशेषाः ज्ञातव्याः। किं तर्हि ऊचगमादीनामिति वक्तुमिति वार्तिकस्य स्पष्टता जाता वा मान्याः? आम्। सम्यक्, तर्हि अहं चिन्तयामि अद्यतनपाठः एतावान् पर्याप्तः। भवन्तः एतत् सूत्रस्य वार्तिकद्वयस्य च चिन्तनं कुर्वन्तु। स्थः कचा इत्यतः वयम् अग्रिमकक्षायां पठिष्यामः। समीचीनम्। तर्हि मङ्गलाचरणं कुर्मः। ॐ विश्वानि देव सवितुर्दुरितानि परासु वा यद्भद्रन्तः आसु वा। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। श्रौत्रार्हन्ति च नैर्गुण्यैर्महर्षिभिर्हृदिवन्तोऽष्टुयमानोऽप्यगुणो विभुर्विजयते तराम्। पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः पाणिनिकात्यायनपतञ्जलिभ्यः शब्दविद्यासम्प्रदायकर्तृभ्यो नमऋषिभ्यो मुनिभ्यो गुरुभ्यश्च नमो नमः। नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः। एवञ्च वैयाकरणसिद्धान्तकौमुदीत्याख्यस्य ग्रन्थस्य पूर्वकृदन्तप्रकरणस्यास्य एषः पञ्चषष्टितमः पाठः अस्माकं क्रमसम्पन्नतामगात्। अग्रिमकक्षायाम् अग्रिमं विषयमादाय सूत्रमादाय पुनरुपस्थिताः भविष्यामः। तावता नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः नमः। नमो नमः। शुभदिनम्।